समास्ते वारुणे लोके वरुणानीरताकुलः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्धयोगिभिः परिवारितः वायुसाधनसंसिद्धयोगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिप उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिप यक्षाधिराजस्तत्रास्ते वृद्धिर्वृद्ध्यादिशक्तिभिः यक्षाधिराजस्तत्रास्ते वृद्धिर्वृद्ध्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्दिलोधननायकः नवभिर्निधिभिर्युक्तस्तुन्दिलोधननायकः मणिभद्रः पूर्णभद्रो मणिमान्मणिकन्धरः मणिभद्रः पूर्णभद्रो मणिमान्मणिकन्धरः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः